बन्धनात् मुक्तं प्राप्नुवन्ति, स्वर्गे स्थानं प्राप्नोति। 4/2022 वर्षे मार्गशीर्षमासः कदा आरभ्यते इति नियमः महत्त्वं च अत्र ज्ञातव्यम्। मार्गशीर्षमासः 16 नवम्बर 4/2022 आरभ्य 15 डिसेम्बर 4/2022 पर्यन्तं भविष्यति। तदनन्तरं पौषमासः आरभ्यते। अस्मिन् वर्षे मार्गशीर्षमासस्य प्रथमदिने वृश्चिकसङ्क्रान्तिः अपि अस्ति। अस्मिन् दिने सूर्यः वृश्चिकराशिं गमिष्यति। श्रीकृष्णः स्वयम् एव अवदत् यत् मार्गशीर्षबृहत्सं तथा सामना गायत्री छन्दसमाहम्। मासानन मार्गशीर्णोः मृतुनुं कुसुमाकर